हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 15. दिनम्। अत्र द्वितीयाध्याये द्विसप्ततिः श्लोकाः सन्ति। तत्र आदौ प्रथमभागम् इति वयं पश्यामः चेत् 9 श्लोकाः भवन्ति। दशमश्लोकादारभ्य द्वितीयभागः भवति। अत्र प्रथमभागे विषयः कः इति चेत् तत्र पुनः अर्जुनस्य विषादः एव तत्र दृश्यते। पुनः विषीदन्तम् अर्जुनं प्रति पुनः कृष्णं किञ्चित् वदति। ततः परं पुनः अर्जुनः स्वनिर्णयमपि सः अग्रे वक्ष्यति। तद् एकवारं पश्यामः। अस्तु, अत्र इतोपि एकः विषयः अस्माभिः ज्ञातव्यः। अस्मासु अयं प्रश्नः स्यात्, किमर्थं प्रथमाध्याये कृष्णः किमपि न उक्तवान्। यदा अर्जुनः कृष्णं प्रति एवम् उक्तवान्, सेनयोः उभयोः मध्ये रथं स्थापयति इति यदा उक्तवान्, तदानीमेव कृष्णः अभिप्रायम् अवगम्य किमर्थं अर्जुनः तथा वदति इति अवगम्य तत्रैव स्थगयितुम्, इत्युक्ते तथा अकृत्वा साक्षात् एतत् सर्वं न समीचीनं नास्ति इति तत्रैव उपदेशम् अपि कर्तुं शक्नुयात् कृष्णः। परन्तु तथा न कृतवान्। आदौ यदा अर्जुनः उभयोः मध्ये स्थापयति इति उक्तवान्, तदानीम् उभयोः मध्ये स्थापितवान्। ततः परम् अग्रे यदा अर्जुनः स्वस्य विषादं प्रकटीकरोति, तत्सर्वं कृष्णः शृण्वन् भवति। पुनः अत्र अपि कृष्णः किञ्चित् तत्र वदति। पुनः तत्र अपि अर्जुनः तस्य उत्तरं पुनः वदति। तदपि पुनः कृष्णः शृणोति। अत्र प्रश्नः भवति, किमर्थं तत्र कृष्णः आदौ उपदेशं न कृतवान् इति प्रश्नः भवति। तत्र उत्तरं तु एवमेव भवति। वस्तुतः यदा उपदेशः किञ्चन दीयते, तदानीं यः उपदेशं प्राप्नोति तस्य काचित् अर्हता भवेत् इति तत्र न्यायः। इत्युक्ते यदि यः कोऽपि आगत्य कस्याश्चित् समस्याः विषयं वदति, तदानीं साक्षात् उपदेशः न दातव्यः। यदि उपदेशस्वीकर्तॄणां काचित् अर्हता भवति, तदानीम् उपदेशः देयः इति न्यायः। अत्र तर्हि उपदेशप्राप्त्यर्थम् अर्हता का अस्ति इति एकवारं वयं पश्यामः। तत्र वस्तुतः 4 सोपानानि दृश्यन्ते। यः तानि 4 सोपानानि उत्तीर्य इच्छति तदानीम् उपदेशः देयः इति तत्र विषयः वर्तते। अतः एव अत्र यद्यपि अर्जुनः तावन्तं विषादं प्रकटीकरोति, तथापि कृष्णः तूष्णीं भवति। अत्र पुनः द्वितीयाध्याये उपदेशस्य आरम्भं करोति कृष्णः, यतः तदानीमेव अर्जुनः अर्हतां प्राप्तवान् इति मत्वा ततः परम् उपदेशं दातुं सः आरभते। तर्हि उपदेशप्राप्त्यर्थम् अर्हता का अस्ति इति चेत् तत्र 4 सोपानानि भवन्ति। एतद् वस्तुतः लौकिकविषये अपि वयं द्रष्टुं शक्नुमः। इदानीं रोगविषये तद् सम्यक् दृश्यते। उदाहरणं, कश्चन रोगः अस्ति इति चिन्तयामः। प्रथमम् अस्माभिः अथवा रोगिणा तद् अवगन्तव्यं। तत्र रोगिणी तत्र रोगः अस्ति इति तेन अवगन्तव्यं प्रथमम्। द्वितीयं, तस्मात् रोगात् मोक्षः एषितव्यः तेन रोगिणा। अत्र रोगः अस्ति इति चिन्तयामः, ज्वरः वा कोऽपि रोगः अस्ति, तस्मात् विमोचनं प्राप्तव्यम् इति तस्य चिन्तनं भवेत् द्वितीयं। तृतीयं तु, तस्मात् विमोचनं प्राप्तुं तेन किमपि कर्तुं किमपि नास्ति इत्यपि अवगन्तव्यम्। इदानीं ज्वरः वा अथवा कश्चन रोगः अस्ति, रोगात् विमोचनं प्राप्तुम् इच्छति, द्वितीयं सोपानं। तृतीये सोपाने विमोचनार्थं मया किमपि न कर्तुं न शक्यते इति तस्य तथा अवगमनं भवेत् तस्य। तत् तृतीयं सोपानम्। अनन्तरं चतुर्थं सोपानं भवति वैद्यस्य शरणागतिः। ततः परं वैद्यं प्रति गच्छति।
ततः परं वैद्यः यद्यद् वदति यथा वदति तथा रोगी करोति, ततः परं रोगी विमोचनं प्राप्नोति। सो तथैव अत्र उपदेशप्राप्तौ अपि तादृशक्रमः एव दृश्यते। अत्र उपदेशः किं निमित्तम् अत्र उपदेशः क्रियते इति चेत् वस्तुतः अत्र वेदान्तर शास्त्रज्ञानार्थम् अत्र उपदेशः क्रियते। अत्र अस्मिन् विषये चत्वारि सोपानानि तादृशानि एव भवन्ति। अत्र प्रथमं सोपानं भवति संसारज्ञानम् इति। प्रथमं ये केऽपि एतत् ज्ञानं प्राप्तुम् इच्छन्ति तेषां प्रथमं सोपानम् अत्र संसारः इति कश्चन विषयः वर्तते। सः संसारः अस्मासु सर्वेषु अपि अस्ति इति ज्ञानं प्राप्तव्यम्। अत्र ज्ञानं प्राप्तव्यम् इत्यनेन केवलं पुस्तकं पठित्वा अत्र सर्वेषु संसारः अस्ति इति ज्ञानं नास्ति। एतत् ज्ञानम् अनुभवनीयं स्वेन। स्वयम् अनुभूय आम् संसारः मयि अस्ति इति ज्ञानं भवेत् प्रथमम्। यदा तथा ज्ञानं भवति तत् प्रथमं सोपानम्। अत्र पुस्तकं दृष्ट्वा पुस्तकं पठित्वा कस्यचित् श्रवणेन वा वयं सर्वे संसारिणः, अस्मासु संसारः वर्तते इत्येतत् ज्ञानं भिन्नं, स्वस्य अनुभवः भिन्नः भवति। अत्र अनुभवाधीनं भवति। सो यदि अनुभवः तादृश अनुभवः भवति, अहं संसारी, मयि संसारः वर्तते इत्ययम् अनुभवः यदा भवति तदानीं तद् प्रथमं सोपानं भवति। अत्र संसारः भवति, संसारेण मम शोकः भवति, क्रोधः भवति, पुनः भयं भवति, एते भावाः सम्भवन्ति इत्येतत् ज्ञानं यदा स्वयं वयम् अनुभवामः तदानीं वयं प्रथमं सोपाने स्मः इति अर्थः। तत्र द्वितीयं सोपानं भवति मुमुक्षा इति। अत्र तस्मात् संसारात् मोक्षः भवेत्, अहं मोक्तुम् इच्छामि इत्ययं चिन्तनं यदा भवति तदानीं सः द्वितीये सोपाने अस्ति इति अर्थः। प्रायशः केचन संसारः अस्ति इति ते जानन्ति, परन्तु अग्रे तस्मात् मोक्तुं न इच्छन्ति। एवमेव जीवनं भवति इति मत्वा तथैव जीवन्ति केचन। परन्तु केचन संसारेणेव एतत् सर्वं भवति, अहं तस्मात् मोक्तुम् इच्छामि इत्यपि ते चिन्तयित्वा तेषु मुमुक्षा अपि भवति। मुमुक्षा नाम मोक्तुम् इच्छा, तस्मात् संसारात् मोक्तुम् इच्छा भवति। यदि तादृशी इच्छा भवति तद् द्वितीयं सोपानं भवति। तृतीयं सोपानं तु अशक्यत्वम् इति। अशक्यत्वं नाम अत्र संसारः अस्ति इति अङ्गीकृतं, संसारात् मोक्तुम् इच्छामि इत्यपि निर्णीतम्। इदानीं मोक्षार्थं मया किमपि कर्तुं न शक्यते, मया किमपि न शक्यते इति भावः यदा भवति तदानीं तृतीयं सोपानं भवति। इत्युक्ते तन्नाम मोक्षम् इच्छामि, परन्तु मोक्षात् मया किमपि कर्तुं न शक्यते, तथा भावः यदा भवति तदा तद् अशक्यत्वम् इति उच्यते। तद् तृतीयं सोपानं भवति। अत्र पश्यामः चेत् एतावत् पर्यन्तम् अयम् उपदेशः न देयः। यदि संसारः अस्ति इति ज्ञानं भवति चेदेव तदानीं साक्षात् मोक्ष साधनं किम् इति वयं न वदामः इति तत्र भावः। पुनः अशक्यत्वम्। अनन्तरं चतुर्थं सोपानं किं भवति? शरणागतिः। तदानीं शरणागतिः नाम तत्र गुरौ शरणागतिः वा अथवा शास्त्रे शरणागतिः वा अथवा भगवती शरणागतिः वा, अत्र शरणागतिः भवेत्। इत्युक्ते मया कर्तुं न शक्यते, अत्र अहं शरणागतिं करोमि। तत्र यद्यद् अहम् आदिष्टः भवामि तथा अहं करोमि, अहं मोक्षं प्राप्नोमि इति भावः यदा भवति तदानीं सोपानम् उत्तीर्णः भवति सः। यदा शरणागतिः भवति तदानीमेव सः उपदेशं प्राप्तुम् अर्हति। इत्युक्ते यावत् पर्यन्तं यः कोऽपि आगत्य यत्किमपि वदति, स्वस्य समस्यां वदति, तावत् पर्यन्तं वदति, तदानीम् उपदेशः दातव्यः इति नास्ति। केवलं शृणुमः, तूष्णीं भवामः। यदा
तेषां शरणागतिः दृश्यते तदानीम् उपदेशः दातव्यः इति अत्र सो तथैव अत्रापि पश्यामश्चेत् अर्जुनः आदौ स्वस्य विषादं प्रकटीकरोति प्रकटीकृत्वा अन्ते अस्मिन् अध्याये सप्तमे श्लोके अत्र पश्यामश्चेत् शाधिमां त्वां प्रपन्नम् इत्यनेन तत्र तस्य शरणागतिः दृश्यते सो ततः परमेव कृष्णः आत्मज्ञानं बोधयितुम् आरभते इति क्रमः तत्र अतः अत्र प्रश्नः कः किमर्थं कृष्णः प्रथमाध्याये किमपि न उक्तवान् अत्र किमर्थम् उपदेशस्य आरम्भः द्वितीयाध्याये भवति इति चेत् तत्र क्रमः तत्र विषयः अयमेव दृश्यते अत्र उपदेश अर्हतायाः ज्ञानं भवेत् इति अत्र आशयः छात्राणाम् अस्माकं छात्राणां तथैव तत्र अर्जुनस्य उपदेश अर्हता तावत्पर्यन्तं नास्ति यदा उपदेश अर्हतां सः प्राप्नोति तदानीं कृष्णः उपदेशं कर्तुम् आरभते इति ज्ञेयम् that's all for today. Thank you all for watching this video online. If you have any comments or feedback, you can post them in the comment section below. So there is a specific feedback form for this course. I strongly recommend you fill up that feedback form so I can get right feedback. You can also suggest any change needed in the feedback. And thank you all for watching this video online. Let us meet in the next session. Dhanyavadaha.